ज्येष्ठराजं ब्रह्मणा ब्रह्मणस्पतपारश्रृण्वन्नो दिवस्येदसादनम् प्रणो देवी सरस्वती वाजे वाजिनीमती धीनामवित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ तच्छय्योरावृणीमहे ॐ तच्छय्योरावृणीमहे ॐ तच्छय्योरावृणीमहे स्वस्तिर्मानुषेभ्यः
स्वस्तिर्मानुषेभ्यः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् ऊर्ध्वं जिगातु भेषजम् ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शन्नो अस्तु द्विपदे शन्नो अस्तु द्विपदे शञ्चतुष्पदे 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 ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः यज्ञपतये दैवी स्वस्तिरस्तु नः दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शन्नो अस्तु द्विपदे शञ्चतुष्पदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ शान्ति शान्ति शान्तिः अत्यतिष्ठद्दशाङ्गुलम् स
सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद् सहस्राक्षः सहस्रपाद् स भूमिं विश्वतो मृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यं यद्भूतं यच्च भव्यं उतामृतत्वस्येषानः यदन्ने नातिरोहते यदन्नेनातिरोहते उतामृतत्वस्येषानः यदन्नेनातिरोहते
यदन्नेनातिरोहति एतावानस्य महिमा अतोज्यायागश्च पुरुषः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद् सभूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष हि वेदगुं सर्वम् यद्भूतं यच्च भव्यम् एतावानस्य महिमा अतोज्यायागश्च पुरुषः पादोऽस्य विश्वाभूतानि पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादस्यामृतम् दिवि त्रिपादूर्ध्वा उदैत्पुरुषः त्रिपादूर्ध्वमुदैत्पुरुषः ततो विश्वं व्यक्रामत् साशनानशने अभि तस्मात् विराड जायता विराज
यत् पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यम् वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धभिः सप्तास्यासन् परिधयः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसविधकृताः देवायज्ञं तन्वानाः अवध्नं पुरुषं पशुम् अवध्नं पुरुषं पशुम् तं यज्ञं परिहि क्षिप्रौक्षन्न तं यज्ञं परिहि शिप्रौक्षन्न पुरुषं जातमग्रतः त्रिसप्तसविधकृताः देवायज्ञं तन्वानाः
देवायद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुम् तञ्यज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमक्रतः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीदाज्यम् ग्रीष्मयित्वशरद्धभिः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवायद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुम् तञ्यज्ञं बर्हिषि प्रोक्षन्न पुरुषं जातमक्रतः ॐ